गच्छति अवज्ञा भोगस्य अनभिप्रेतत्वं मन्यमाने तत्रापि भुक्तभोगामिति तद्दष्टदोषेण परित्यक्तेति ज्ञायते। अतएव तदपेक्षा सर्वस्य न तस्य कस्यचिदपेक्षा सर्वेषामेव सेवकत्वात् उपेक्षामपि। तर्हि विगत रूपेण किमिति तिष्ठतीत्याशंक्या यस्य अनवद्याचरितमिति। यस्य महादेवस्य अनवद्यमाचरितं सर्वविषयत्यागेन स्व आत्मचिन्तनोपम मनीषिणो बुद्धिमन्तो मोक्ष उपायान्विषे अतएव अविद्यापटलं विवशवो अविद्याभेदनार्थं प्रवृत्ता आचारितं भ्रमन्ति। नहीं महादेव आद्य मनुष्यो न तिष्ठेत् तावत् कस्यचित् ज्ञानं भवति। अतएव भगवान महादेव नित्य निवृत्तार्थमपि लोकार्थं पिशाचर्यम् आचरति। मतान्तरे महान् हीनभावं प्राप्नोति चेत् तदा मुच्यते समभावे संसार उत्कर्ष अहंकारहीनभाव। अतः सतां स्वयं तथा भूतापि शिक्षका इति गतिर्भवति। उपदेष्टा फलं वा देवोत्तमत्वं पिशाचर्यामेव उपकर्ष एवं मनुष्य गोमृग कवचार्थं कर्तव्येति उपदेश। एवं लोके निंदितो महादेव कथमेवं स्तूयते तथा हसन्ति। तत्पदं गन्तुम् अशक्यं तं हसन्ति निन्दन्ति इति अर्थः। यस्य सर्वकालार्थं प्रवृत्तस्य आचारितं सुदुर्भगा इति च भाग्यरहितः सर्वोऽपि स समानं दृष्ट्वा स विलक्षितं वास्तव तद्विपरीतं तु हसति तद्वैलक्षण्यमः स इति पुनर्ज्ञान आत्मनां तदा आत्मतत्त्वस्य अन्यत्र अज्ञा बहिर्मुखः। अतएव अविदुष सम्यक् विहितं भगवच्चरित्रं न जानन्ति। वैलक्षण्यम् अभिनिवेश एव निन्दायां हेतु इति निन्दिकानां विषयाभिनिवेशमः आयुरेति। वस्त्राणि उष्णिकादीनि माल्यानि पुष्पाणि आभरणानि कनकादीनि अनुलेपनानि चन्दनानि चत्वारि ते पदार्था देहपुलान हेतु। ये पुनः तदुपलालका ते देहाभिमानिना इति निश्चितम्। वस्तुतः स्वयं देह स्वभोजनम् घ्रामयो तेषां मरणं सम्भवान् न गृह्यादीनं ग्रहणं केवलं फलानेन धर्मो वा भवेदिति तन्निवृत्त्यर्थमास्व आत्मदेव स्वपदेन भगवत्तत्वेन तद्यादिष्टात्वेन उपलानं व्यावर्तितम् अनथा भोगे आत्मनीति पक्षो विरुद्धे। ननु महादेवस्य पिशाचर्यां किमिति एवम् अभिप्रायं कल्पते। शाप पिशाचत्वं जातमिति कथं न उच्यते आशंका ब्रह्मादयेति। भवेदेतं देवं यद उत्कर्ष हेतु न स्यात् सर्वोत्कृष्टलोके ब्रह्मादय येन महादेवेन कृता मर्यादा मोक्षमपि व्याप्य वर्तन्ते सेतुरूपा तेषां परिपालकम् आज्ञाकारिण इत्यर्थ। इदं च विश्वं यत् कारणं या माया कारणं यस्य सा माया आज्ञाकारिणी। आज्ञां चेत् प्रयते तदा माया महादेव भोगार्थं ब्रह्माण्ड कोटिसुजित् एवं विश्वकारणं विश्वप्रवर्तकान् च यो नियमयति तस्य पिशाचर्यां विलम्बनमेव अनुकरणम्। तथा ब्राह्मणा कौतुकाविष्ट पिशाचादिवेशान् करोति तदपि तस्य अनुचितम् अतो विमोमा न ततो अन्य कश्चिन् महान् अस्ति विलम्बनेन या रसयुक्तं कुर्यात् तथापि करोति इत्यास्य तदा होइति। एवं महादेव भक्तं महादेव गुणकथनेन तत्परां करिष्यामीति कुते अपि श्रोत्रे सा उद्गतकामा न निवृत्ता ध्यादित्यः एवमिति। वाचनिकेव प्रतिकार करना सब परित्यज्य कायिकं व्यापारं कुर्वन्ति स च वक्तव्यं तदुक्तो अर्थो न बुद्धयति। एवं भक्ता सम्यक् वादेव कृते संवादेव कृते सम्यक् विदिते ज्ञाते सति वा तथापि मन्मथो मथिता आशया अवासो जगः। एवं धाष्टं वृषल्या भवतीति तद्दृष्टान्त ब्रह्मर्षयति च क्षोभकरणं मारणं च निवारयति। वस यग्रानेन क्षोभो अज्ञातो भविष्यति वासो जग्रह। इन्द्रियमन्थनं विवेकदर्याद्यानोत्पादकर्थम् एकान्तत्वाद्धतोत्पाद च तथा भावतसौ। एवं तया कृते यज्जातं जलः स विदिते अथेति वचनं भावाद्यार्थं भार्यात्वादपि तदिच्छापरणम्। विकर्मणं कर्मनाशे कालकृतं विदित्वादिष्टाय कालाय नस्वान् गति अर्थ कर्मणे द्वितीया चतुर्थ विधानान् विष्टायति चतुर्थी। रहस्य एकांत अग्निहोत्र ग्रहं परित्यज्य
ग्रहांतर्यते वैदिक प्रकारेण गर्भदान प्रकारेण अंतया सौपविवेश हेतु आश्चर्येण महतो विकर्मणि प्रभुति एवं गर्भदानं कृत्वा अथोपस्पृश्यति अत्रापि भिन्न कर्म प्रायश्चित्तार्थ काम भावार्थार्थेव सलीलम् उपस्पृश्यति ज्ञात्वान् प्राणायामादि देहो दोषानिति दोषभावार्थं प्राणानां यस्य भाग्यत तन्निर्वस्याद्य कृत्वा ध्यायन् भगवत् चरणारविन्दं ज्ञानमार्गानुसारिणं ब्रह्मज्योति सर्वप्रकाशकं विरजम् अविद्यानाशकं ध्यायन् जगाति प्रणवार्थं ध्यायन् प्रणवं जगातीति अर्थः एवं ऋषे प्रायश्चित्तं मुक्त्वा तस्यापि यतो उचितम् अपराधम् अहं प्रायश्चित्तमः दीति इति शब्द पूर्वभावं व्यावर्त्यर्थं कर्मण्यवद्यं कर्मावद्यं अग्निहोत्रमध्ये निन्दितं करणं तेन विदिता अन्यतो न विदितम् अतः तेन प्रसिद्धेन अपराधेन विदिता सत्य उपसंगम्यम् अभ्याभाषते इति संबंधः भारतीति संबोधनं ब्रह्मा भावय भ्रान्तेव परम एकविदं मन्यते पुरकत्वान् भाव्यार्थं ज्ञानाञ्च विप्रसिद्धम् अधोमुखी इति सांकान्तर्भवय निषिद्ध च न भावय न तस्मत्ता उक्त प्रायश्चित्तम् अंगत्वान् कालस्यापि न साक्षात् धर्म हेतुकम् अतः अकाले कुतो गर्भ अकृतो भवति एवं अकाले कुतो गर्भो अकृतो भवति तथा केवलं कालस्य न बाधकत्वमिति कर्म स्वभाव